अभूवन्तस्मात् तस्माद्विधृताः विधृता अध्वानः विधृता इति विधृताः अध्वानो भूवन् अभूवन्न न पन्थानः पन्थानः समरुक्षन् अरुक्षन्नन्तर्वेदी अन्तर्वेद्यन्यः अन्तर्वेदीत्यन्तः वेदी अन्यः पादः पादो भवति भवति बहिर्वेदी बहिर्वेद्यन्यः बहिर्वेदीति बहिः वेदी अन्योथा अथानो अन्वाः आहाध्वनाम् अध्वनाम् विधृत्यै विधृत्यै पथाम् विधृत्या इति विधृत्यैः पथामसगुम्रोहाय असगुम्रोहायाथो असगुम्रोहायेत्यसं रोहाय अथो भूतम् अथो इत्यथो भूतम् चैव एव भविष्यत् भविष्यच्च चाव अवरुन्धे रुन्धेथो अथो परिमितम् अथो इत्यथो परिमितम् च परिमितमिति परिमितम् चैव एवापरिमितम् अपरिमितम् च अपरिमितमित्यपरिमितम् चाव अवरुन्धे रुन्धेथो अथो ग्राम्यान् अथो इत्यथो ग्राम्यागुश्च चैव एव पशून् पशूनारण्यान् आरण्यागुश्च चाव अवरुन्धे रुन्धेथो अथो देवलोकम् अथो इत्यथो देवलोकम् च देवलोकमिति देवलोकम् चैव एव मनुष्यलोकम् मनुष्यलोकम् च मनुष्यलोकमिति मनुष्यलोकम् चाभिजयति जयति देवाः देवा वै सामिधेनीः सामिधेनीरनूच्य सामिधेनीरिति सामिधेनीः अनूच्य यज्ञम् अनूच्येत्यनूच्य यज्ञम् नानु अन्वपश्यन् अपश्यन् सः स प्रजापतिः प्रजापतिस्तूष्णीम् प्रजापतिरिति प्रजापतिः तूष्णीमाघारम् आघारमित्याघारम् आघारयत् अघारयत्ततः ततो वै देवाः देवा यज्ञमनो अन्वपश्यन् अपश्यन् तूष्णीमाघारम् आघारमाघारयति आघारमित्याघारम् आघारयति यज्ञस्य आघारयतीत्याघारयति यज्ञस्यानुख्यात्यै अनुख्यात्या अथो अनुख्यात्या इत्यनुख्यात्यैः अथो सामिधेनीः अथो इत्यथो सामिधेनीरेव सामिधेनीरिति सामिधेनीः एवाभ्यनक्ति अनक्त्यलूक्षः अलूक्षो भवति यः य एवम् वेदाथो अथो तर्पयति अथो इत्यथो
तर्पयत्येव एवैनाः येनास्तृप्यति तृप्यति प्रजया प्रजया पशुभिः प्रजयेति प्रजया पशुभिर्यः पशुभिरिति पशुभिः य एवं वेद वेदयत् यदेकया एकया घारयेत् आघारयेदित्याघारयेत् एकां प्रीणीयात् प्रीणीयाद्यत् द्वाभ्यां द्वे प्रीणीयात् द्वे इति द्वे प्रीणीयाद्यत् यत्तिसृभिः तिसृभिरति तिसृभिरिति तिसृभिः अति तत् तद्रेचयेत् रेचयेन्मनसा मनसा आघारयति घारयति मनसा मनसा हि ह्यनाप्तम् अनाप्तमाप्यते आप्यते तिर्यञ्चमा आघारयति घारयत्यचम्बट्कारम् अचम्बट्कारम् वाक् अचम्बट्कारमित्यचम्बट्कारम् वाक् च मनः मनश्च चार्तीयेताम् आर्तीयेतामहम् अहम् देवेभ्यो हव्यम् वहामीति इति वागब्रवीद अब्रवीदहम् देवेभ्य इति मनस्तौ तौ प्रजापतिम् प्रजापतिमिति प्रजापतिम् प्रश्नमैतागुंसः सोऽब्रवीत् प्रजापतिः प्रजापतिर्दूतीः प्रजापतिरिति प्रजापतिः दूतीरेव त्वम् मनसोऽसि असि यद्भिः मनसा ध्यायति तद्वाचा वदतीति इति तत्खलु तुभ्यन्न न वाचा जुहवन्निति अब्रवीत् तस्मान् मनसा प्रजापतये जुह्वति प्रजापतय इति प्रजापतये जुह्वति मनः मन इव हि प्रजापतिः प्रजापतिरिति प्रजापतिः प्रजापतेरिति प्रजापतेः आप्त्यै परिधीनिति परिधीन् सम्माष्टि पुनात्येव येनान् त्रिर्मध्यमम् त्रयो वै प्राणा इति प्राणाः प्राणानेव प्राणानिति प्राणान् अभिजयति दक्षिणार्ध्यम् त्रयः दक्षिणार्ध्यमिति दक्षिणार्ध्यम्
त्रय इमे लोकाः लोका इमानेव एव लोकानभिजयति जयति त्रिरुत्तरार्ध्यम् उत्तरार्ध्यम् त्रयः उत्तरार्ध्यमित्युत्तर अर्ध्यम् त्रयो वै देवयानाः पन्थानः देवयाना इति देवयानाः पन्थानस्तानेव अभिजयति जयति उपवाजयति त्रयः त्रयो वै देवलोकाः देवलोका इति देवलोकानिति देवलोकान् अभिजयति जयति द्वादश सम्पद्यन्ते द्वादश मासाः संवत्सर इति संवत्सरमिति संवत्सरम् एव प्रीणात्यथो संवत्सरम् अथो इत्यथो संवत्सरमेव संवत्सरमिति संवत्सरम् एवास्मै उपदधाति सुवर्गस्य लोकस्य सुवर्गस्येति सुवहागस्य लोकस्य समष्ट्या आघारम् समष्ट्या इति समष्ट्यै आघारमित्याघारम् घारयति तिर इव वै सुवर्गो लोकः सुवर्ग इति सुवहागः लोकः सुवर्गमेव सुवर्गमिति सुवहागम् अस्मै लोकम् प्ररोचयति ऋजुमा घारयति ऋजुरिव इव हि प्राणः सन्ततम् प्राण इति प्राणः सन्ततमिति सन्ततम् घारयति प्राणानामन्नाद्यस्य प्राणानामिति प्राणानाम् अन्नाद्यस्य सन्तत्यै अन्नाद्यस्येत्यन्ना अद्यस्य सन्तत्या अथो सन्तत्या इति सन्तत्यै अथो रक्षसाम् अथो इत्यथो रक्षसामपहत्यै अपहत्या इत्यपहत्यै यं कामयेत प्रमायुकः स्यात् प्रमायुक इति प्रमायुकः स्यादिति जिह्मम् तस्या घारयेत् प्राणमेव प्राणमिति प्राणम् जिह्मम् नयति ताजक् प्रमीयते मीयते शिरो वै
वा एतत् एतद्यज्ञस्य यज्ञस्य यत् यदाघारः आघार आत्मा आघार इत्याघारः आत्मा ध्रुवा ध्रुवाघारम् आघारमाघार्य आघारमित्याघारम् आघार्य ध्रुवाम् आघार्येत्याघार्य ध्रुवागुंसम् समनक्ति अनक्त्यात्मन् आत्मन्नेव एव यज्ञस्य शिरः शिरः प्रतिदधाति दधात्यग्निः देवानां दूतः दूत आसीद्दैव्यः दैव्योऽसुराणाम् असुराणां तौ प्रजापतिम् प्रजापतिमिति प्रजापतिम् प्रश्न्यमैताम् ऐतागुंसः स प्रजापतिः प्रजापतिर्ब्राह्मणम् प्रजापतिरिति प्रजापतिः ब्राह्मणमब्रवीत् एतद्वि विब्रूहि ब्रूहीति आश्रावय श्रावयेति इदं देवाः शृणुतेति इति वावतत् तदब्रवीत् अब्रवीदग्निः अग्निर्देवः देवो होता होतेति इति य एव देवानां तमवृणीत ततो देवा अभवन् परासुराः असुरा यस्यैवम् एवं विदुषः प्रवरम् प्रवृणते प्रवरमिति प्रवृणते भवति प्रवृणत इति प्रवृणते भवत्यात्मना परास्य अस्य भ्रातृव्यो भवति यद्ब्राह्मणः ब्राह्मणश्च ब्राह्मणः अब्राह्मणश्च च प्रश्नमेयाताम् ब्राह्मणाय एयातामित्यायाताम् ब्राह्मणायाधिब्रूयात् ब्राह्मणायाध्याः अध्याहात्मने अध्याहेत्यधि आत्मनेधि अध्याः आहयत् ब्राह्मणं पराहात्मानं पराहेति परा आत्मानं पराह तस्मात् ब्राह्मणो न परोच्यः परोच्य इति परा उच्यः आयुष्टे आयुर्दाग्ने आयुर्दा इत्यायुः गाः अग्न आप्यायस्व सन्ते तेवा अवते ते हेड उदुत्तमम्
उत्तमम् उत्तममित्युत्तमम् प्रणः नो देवी देव्या आनः नो दिवः दिवोऽग्नाविष्णो अग्नाविष्णो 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 इत्यग्नाविष्णो अग्नाविष्णो इमम् अग्नाविष्णो इत्यग्नाविष्णो इमम् मे वरुण वरुण तत् तत्त्वा त्वायामि याम्युद् उदो उद्यम् त्यञ्चित्रम् चित्रमिति चित्रम् अपान्नपात् नपादा आहि ह्यस्थात् अस्तादुपस्थम् उपस्थम् जिह्मानाम् उपस्थमित्युपस्थम् जिह्मानामूर्ध्वः ऊर्ध्वो विद्युतम् विद्युतम् वसानः विद्युतमिति विद्युतम् वसान इति वसानः तस्य ज्येष्ठम् ज्येष्ठम् महिमानम् महिमानम् वहन्तीर्हिरण्यवर्णाः हिरण्यवर्णाः परि हिरण्यवर्णा इति हिरण्यवर्णाः परियन्ति यन्ति यह्वीः यह्वीरिति यह्वीः समन्याः अन्यायन्ति उपयन्ति यन्त्यन्याः अन्याः समानम् समानमूर्वम् ऊर्वन्नद्यः नद्यः पृणन्ति पृणन्तीति पृणन्ति तमो उशुचिम् शुचिकुम् शुचयः शुचयो दीदिवागुंसम् दीदिवागुंसमपाम् अपान्नपातम् नपातम् परितस्थुः तस्थुरापः आप इत्यापः तमस्मेराः अस्मेरायुवतयः युवतयो युवानम् मर्मृज्यमानाः मर्मृज्यमानाः परियन्ति यन्त्यापः आप इत्यापः स शुक्रेण शिक्वना रेवदग्निः अग्निर्दीदाय निध्मः अनिध्मो घृतनिर्निगप्सु घृतनिर्निगिति घृतानिर्निक् अप्स्वित्यपुसु इन्द्रावरुणयोरहम् इन्द्रावरुणयोरितीन्द्रावरुणयोः अहगम् सम्राजो रवः सम्राजोरिति सम्राजोः आवृणे वृण इति वृणे तानः नो मृडातः मृडात ईदृशे ईदृश इतीदृशे इन्द्रावरुणा युवम् इन्द्रावरुणेतीन्द्रावरुणा युवमध्वराय अध्वराय नः नो विषे जनाय महि शर्म यच्छतमिति यच्छतम् दीर्घप्रयज्युमिति दीर्घप्रयज्युम् अतियः यो वनुष्यति वयम् जयेम पृतनासु दूढ्य इति दूढ्यः आनः नो मित्रावरुणेति मित्रावरुणा प्रबाहवा बाहवेति बाहवा त्वन्नः नो अग्ने वरुणस्य विद्वान् देवस्य हेडो वा अवयासि सीष्ठाः यासि सीष्ठा इति यासि सीष्ठाः यजिष्ठो वह्नितमः
वह्नितमः शोषुचानः वह्नितम इति वह्नितमः शोषुचानो विश्वा विश्वाद्वेषागुंसि द्वेषागुंसि प्रमुमुग्धि मुमुग्ध्यस्मद् अस्मदित्यस्मद् सत्वम् त्वन्नः नो अग्ने भमः अभमो भव बभूति ऊती नेदिष्ठः नेदिष्ठो अस्या उषसः उषसो व्युष्टौ व्युष्टाविति वि उष्टौ अवयक्ष्व यक्ष्वनः नो वरुणम् वरुणकुम् रराणः रराणो वीहि मृडीकम् मृडीकगुम् सुहवः सुहवो नः सुहव इति सुहवः न येधीत्येधि प्रप्रायम् प्रप्रेति अयमग्निः अग्निर्भरतस्य भरतस्य शृण्वे वियत् यत्सूर्यः सूर्यो न रोचते बृहद्भाः भा इति भाः अभियः यः पूरुम् पृतनासु तस्थौ दीदाय दैव्यो अतिथिः शिवो नः न इति नः प्रते ते यक्षि प्रते तयर्मि मन्म भुवो यथा वन्द्यो नः नो हवेष्विति हवेषु धन्वन्निव इव प्रपासि प्रपेति असि त्वमग्ने यक्षवे पूरवे राजन्निति राजन् पाजसा विज्योतिषा ज्योतिषेति ज्योतिषा सत्वम् त्वमग्ने प्रतीकेन प्रत्योषा ओषयातु धान्य इति यातु धान्यः वृक्षयेषु दीद्यत् वृक्षयेष्वित्युरुक्षयेषु दीद्यदिति दीद्यत् तगुम् सुप्रतीकगुम् सुप्रतीकमिति सुप्रतीकम् सुदृशग्स्वञ्चम् सुदृशमिति सुदृशम् स्वञ्चमविद्वागुंसः अविद्वागुंसो विदुष्टरम् सपेम विदुष्टरमिति विदुः तरम् सपेमेति सपेम स यक्षद्विश्वा वयुनानि विद्वान् हव्यमग्निः अमृतेषु वोचदिति वोचत अगम्होमुचे विवेश अगम्होमुच इत्यगम्हः मुचे विवेशयत् यन्मावि विनः न क्षत्रमिन्द्रियाणि शतक्रतो नो शतक्रतो इति शतक्रतो अनुते ते दायीति दायी समिधो यजति समिध इति समिधः यजति वसन्तमेव ऋतूनामव अवरुन्धे तनूनपातं यजति तनूनपादमिति तनूनपादम् यजति
ग्रीष्ममेव एवाव अवरुन्धे रुन्ध इडः इडो यजति यजति वरुषाः वरुषा एवाव अवरुन्धे रुन्धे बर्हिः बर्हिर्यजति यजति शरदम् शरदमेव एवाव अवरुन्धे रुन्धे स्वाहाकारम् स्वाहाकारं यजति स्वाहाकारमिति स्वाहाकारं यजति हेमन्तम् हेमन्तमेव एवाव अवरुन्धे रुन्धे तस्मात् तस्मात् स्वाहाकृताः स्वाहाकृता हेमन् स्वाहाकृता इति स्वाहाकृताः हेमन् पशवः पशवो वा अवसीदन्ति सीदन्ति समिधः समिधो यजति समिध इति समिधः यजत्युषसः उषस एव देवतानामव अवरुन्धे रुन्धे तनूनपातं यजति तनूनपातमिति तनूनपातं यजति यज्ञम् यज्ञमेव एवाव अवरुन्धे रुन्ध इडः इडो यजति यजति पशून् पशूनेव एवाव अवरुन्धे रुन्धे बर्हिः बर्हिर्यजति यजति प्रजाम् प्रजामेव प्रजामिति प्रजाम् एवाव अवरुन्धे रुन्धे समानयते समानयत उपभृतः समानयत इति आनयते उपभृतस्तेजः उपभृत इत्युपभृतः तेजो वै वा आज्यम् आज्यम् प्रजाः प्रजा बर्हिः प्रजा इति प्रजाः बर्हिः प्रजासु प्रजास्वेव प्रजास्विति प्रजासु एव तेजः तेजो दधाति दधाति स्वाहाकारम् स्वाहाकारं यजति स्वाहाकारमिति स्वाहाकारं यजति वाचम् वाचमेव एवाव अवरुन्धे रुन्धे दश सम्पद्यन्ते पद्यन्ते दशाक्षरा विराट् दशाक्षरेति दश अक्षरा विराडन्नम् विराडिति विराट् अन्नम् विराट् विराट् विराजा विराडिति विराट् विराजैव विराजेति विराजा एवान्नाद्यम् अन्नाद्यमव अन्नाद्यमित्यन्न अद्यम् अवरुन्धे रुन्धे समिधः समिधो यजति समिध इति समिधः यजत्यस्मिन् अस्मिन्नेव एव लोके लोके प्रतिष्ठति तिष्ठति तनूनपातं यजति तनूनपातमिति तनूनपातं यजति यज्ञे यज्ञ एवान्तरिक्षे अन्तरिक्षे प्रतिष्ठति तिष्ठतीडः इडो यजति यजति पशुषु पशुष्वेव एव प्रतिष्ठति तिष्ठति बर्हिः बर्हिर्यजति यजति ये एव देवयानाः पन्थानः देवयाना इति देवयानाः पन्थानस्तेषु
तेष्वेव एव प्रतितिष्ठति तिष्ठति स्वाहाकारम् स्वाहाकारं यजति स्वाहाकारमिति स्वाहाकारं यजति सुवर्गे सुवर्ग एव सुवर्ग इति सुवर्गे एव लोके लोके प्रतितिष्ठति तिष्ठत्येतावन्तः एतावन्तो वै देवलोकाः देवलोकास्तेषु देवलोका इति देवलोकाः तेष्वेव एव यथा पूर्वं प्रति यथा पूर्वमिति यथा पूर्वं प्रतितिष्ठति तिष्ठति देवासुराः देवासुरा येषु देवासुरा इति देव असुराः येषु लोकेषु लोकेष्वस्पर्धन्त अस्पर्धन्त ते देवाः देवाः प्रयाजैरेभ्यः प्रयाजैरिति प्रयाजैः एभ्यो लोकेभ्यः लोकेभ्योऽसुरान् असुरान् प्रानुदन्त अनुदन्त तत्प्रयाजानाम् प्रयाजत्वम् प्रयाजानामिति प्रयाजानाम् प्रयाजत्वं यस्य प्रयाजत्वमिति प्रयाजत्वम् यस्यैवम् एवं विदुषः प्रयाजा इज्यन्ते प्रयाजा इति प्रयाजाः इज्यन्ते प्रैभ्यः येभ्यो लोकेभ्यो भ्रातृव्यान् नुदतेऽभिग्रामम् अभिग्रामं जुहोति अभिग्राममित्यभिग्रामं जुहोत्यभिजित्यै यः अभिजित्या इत्यभिजित्यै यो वै प्रयाजानाम् मिथुनम् प्रयाजानामिति प्रयाजानाम् मिथुनं वेद प्रजया पशुभिः प्रजयेति प्रजया पशुभिर्मिथुनैः पशुभिरिति पशुभिः मिथुनैर्जायते समिधो बह्वीः समिध इति समिधः बह्वीरिव इव यजति तनूनपातमेकम् तनूनपातमिति तनूनपातम् एकमिव इव मिथुनम् ततः तदिदः इदो बह्वीरिव इव यजति बर्हिरेकम् एकमिव इव मिथुनम् तदेतत् एतद्वै प्रयाजानाम् मिथुनम् प्रयाजानामिति प्रयाजानाम् मिथुनयः य एवं वेद प्रजया पशुभिः प्रजयेति प्रजया पशुभिर्मिथुनैः पशुभिरिति पशुभिः मिथुनैर्जायते देवानाम् वै वा अनिष्टा देवता आसन्नथ अथासुराः असुरा यज्ञमजिघागुंसन्ते ते देवा गायत्रीं व्यौहन्
पञ्चाक्षराणि अक्षराणि प्राचीनानि प्राचीनानि त्रीणि त्रीणि प्रतीचीनानि प्रतीचीनानि ततः ततो वर्म वर्म यज्ञाय यज्ञाय अभवत् अभवद्वर्म वर्म यजमानाय यजमानाय यत् यत्प्रयाजानो याजाः प्रयाजानो याजा युज्यन्ते प्रयाजानो याजा इति प्रयाजा अनुयाजाः युज्यन्ते वर्म वर्मैव एव तत् तद्यज्ञाय यज्ञाय क्रियते क्रियते वर्म वर्म यजमानाय यजमानाय भ्रातृव्याभिभूत्यै भ्रातृव्याभिभूत्यै तस्मात् भ्रातृव्याभिभूत्या इति भ्रातृव्या अभिभूत्यै तस्मात् वरूथम् वरूथम् पुरस्तात् पुरस्ताद् वर्षीयः वर्षीयः पश्चात् पश्चाद्धसीयः ह्रसीयो देवाः देवा वै वै पुरा पुरा रक्षोभ्यः रक्षोभ्य इति रक्षः यः इति स्वाहाकारेण स्वाहाकारेण प्रयाजेषु स्वाहाकारेणेति स्वाहाकारेण प्रयाजेषु यज्ञम् प्रयाजेष्विति प्रयाजेषु यज्ञगुम् सर्गस्थाप्यम् सर्गस्थाप्यमपश्यन् सर्गस्थाप्यमिति संस्थाप्यम् अपश्यन्तम् तद्गस्वाहाकारेण स्वाहाकारेण प्रयाजेषु स्वाहाकारेणेति स्वाहाकारेण प्रयाजेषु प्रयाजेष्विति प्रयाजेषु समस्थापयन् अस्थापयन् वै वा एतद् एतद्यज्ञम् यज्ञम् छिन्दन्ति छिन्दन्ति यत् स्वाहाकारेण स्वाहाकारेण प्रयाजेषु स्वाहाकारेणेति स्वाहाकारेण प्रयाजेषु सर्गस्थापयन्ति प्रयाजेष्विति प्रयाजेषु सर्गस्थापयन्ति प्रयाजान् सर्गस्थापयन्तीति संस्थापयन्ति प्रयाजानिष्ट्वा प्रयाजानिति प्रयाजान् इष्ट्वा हवीगुंषि हवीगुष्यभि अभिहारयति धारयति यज्ञस्य यज्ञस्य सन्तत्यै सन्तत्याथो सन्तत्या इति सन्तत्यै अथो हविः अथो इत्यथो हविरेव एवाकः अकरथो अथो यथा पूर्वम् अथो इत्यथो यथा पूर्वमुप यथा पूर्वमिति यथा पूर्वम् उपैति एति पिता पिता वै वै प्रयाजाः प्रयाजाः प्रजा प्रयाजा इति प्रयाजाः प्रजानुयाजाः प्रजेति प्रजा अनुयाजायत अनुयाजा इत्यनुयाजाः यत्प्रयाजान् प्रयाजानिष्ट्वा प्रयाजानिति प्रयाजान् इष्ट्वा हवीगुंषि हवीगुष्यभिघारयति अभिघारयति पिता अभिघारयतीत्यभिघारयति पीतैव एव तत्पुत्रेण पुत्रेण साधारणम् साधारणम् कुरुते श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् हरिः ओम्। गोविन्द हरि गोविन्द गोविन्द हरि गोविन्द। ॐ नमो